सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशः श्लोकः। तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा। पदच्छेदः। तत्र वा तव पदे अथवा वसन् प्राकृतप्रलये एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डम् ओजसा। अन्वयः। तत्र वा अथवा तव पदे वसन् प्राकृतप्रलये मुक्तताम् एति अथवा स्वेच्छया पुरा खलु ओजसा जगदण्डं संविभिद्य विमुच्यते। सः योगी वेधसः पदम् ईयते इति अस्माभिः 12 श्लोके दृष्टम्। एवं सत्यलोकं प्राप्तः अयं तत्र ब्रह्मलोके वा अथवा तव पदे विष्णुलोके वा वसति। एतस्य योगिनः द्विविधां गतिं वर्णयति अत्र। गति द्वैविध्यम् आह। पश्यामः। तत्र कुत्र? ब्रह्मलोके वेधसः पदे। सत्यलोकः इति वयं श्रुतवन्तः खलु। तत्रैव ब्रह्म विष्णुगिरीशानां लोकाः अन्तर्भूताः। अर्थात् सत्यलोके ब्रह्मलोकोऽस्ति, विष्णुलोकोऽस्ति, शिवलोकोऽपि अस्ति। योगी यत्र कुत्रापि वासं कर्तुं शक्नोति। वैष्णवाः विष्णुलोके वासं कर्तुं शक्नुवन्ति, शैवाः शिवलोके वसन्ति। वदामः खलु स्तोत्राणाम् अन्ते शिवलोकमवाप्नोति शिवेन सह मोदते, विष्णोः पदमवाप्नोति भयशोकादिवर्जितः इति। ब्रह्म विष्णुशिवानाम् उपासकाः तत्तल्लोकं प्राप्य तत्तत्समानान् भोगान् अनुभवन्ति। अतः उच्यते तत्र वा अथवा। अयं पक्षान्तरसूचकः। अथवा तव भगवतः विष्णोः पदे स्थाने वैकुण्ठाख्ये लोके वसन् सुखेन निवसन् योगी सत्यलोकं प्राप्य ब्रह्मलोके वा विष्णुलोके वा सुखेन वसन् प्राकृतप्रलये मुक्ततामेति। प्राकृतप्रलये ब्रह्मप्रलये प्राकृतानां नाम प्रकृतिकार्याणां महदहङ्कार तन्मात्रपञ्चकादीनां प्रलये नाशे ब्रह्मप्रलये। प्राकृतप्रलयः कः? प्राकृतप्रलये किं भवति इति वयं 11 श्लोकस्य अध्ययनावसरे किञ्चित् ज्ञातवन्तः। महाकल्पे प्राकृतप्रलयः भवति। सर्वे 14 लोकाः नश्यन्ति। प्रकृतिकार्याणां महदहङ्कार तन्मात्र पञ्चकादीनां प्रकृष्टः लयः भवति। तेषां उत्पत्तिस्थानेषु लीयन्ते। पञ्चभूतानि पञ्चतन्मात्रासु लयं प्राप्नुवन्ति। पञ्चतन्मात्राः अहङ्कारे लीयन्ते। अहङ्कारः महत्तत्त्वे, महत्तत्त्वं प्रकृतौ, प्रकृतिः परमात्मनि लयं प्राप्नोति। सृष्टिप्रक्रियायाः कश्चित् क्रमः अस्ति खलु। तस्य क्रमस्य व्यतिक्रमेण विपरीतक्रमेण लयः भवति। प्राकृतप्रलये यस्मिन् सर्वमपि नश्यति तस्मिन् सः योगी मुक्ततामेति मोक्षं
मुक्तस्य भावः मुक्तता मुक्तताम् एति मोक्षं प्राप्नोति एति इणुगतौ इत्यस्मात् लट्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम् प्राकृतप्रलये वेधसा सह मुक्तः ब्रह्ममात्रम् अवतिष्ठते इत्यर्थः ब्रह्मेव भवति प्राकृतप्रलये यदा सर्वाणि भूतानि परब्रह्मणि लीयन्ते तदा तैः सह एषः अपि मुक्तः भवति एषा काचित् गतिः इत्थं योगिनः एकविधा गतिः वर्णिता अग्रे अन्यविधां गतिमाह स्वेच्छया पुरा खलु विमुच्यते इति अपरा गतिः वर्ण्यते अत्र पूर्ववाक्यात् अथवा इति पदम् अध्याहार्यमिति आचार्याः सूचयन्ति अथवा स्वेच्छया स्वस्य इच्छया अभिलाषेण आग्रहेण कदाचित् ब्रह्मादिभोगेषु सत्यलोकस्य सुखभोगेषु योगिनः अतिविरक्तिः भवति शीघ्रमेव तस्य मोक्षेच्छा मुमुक्षा जायते यद्येवं सः किं करोति पुरा प्राकृतप्रलयात् प्राक् खलु खलु इति अवधारणे ब्रह्म प्रलयात् पूर्वमेव ओजसा स्वस्य योगबलेन योगाभ्यासेन अर्जितया सिद्ध्या जगदण्डं ब्रह्माण्डं संविभिद्य सम्यक् विभिद्य भेदनं कृत्वा विमुच्यते जगदण्डस्य भेदनं कृत्वा विमुच्यते मुक्तः भवति मोक्षं प्राप्नोति एषा अपरा गतिः यदि सत्यलोक भोगेषु विरक्तिः अनुभूयते तर्हि महाप्रलयात् प्रागेव विमुच्यते कथं सः मुक्तः भवति जगदण्डं ब्रह्माण्डम् ओजसा संविभिद्य स्वस्य योगबलेनेव ब्रह्माण्डकटाहं निर्भिद्य तद्वारा इत्यर्थः ब्रह्मलोकं प्राप्तः योगी ब्रह्मलोके वा भगवता वैकुण्ठाख्ये लोके वा सुखं निवसन् ब्रह्मप्रलये मोक्षं प्राप्नोति इत्येवं योगिनः एका गतिः सः स्वेच्छया एव प्राकृतप्रलयात् प्रागेव स्वयोगबलेन ब्रह्माण्डं सम्यक् विभिद्य मुक्तः भवति इत्येवं योगिनः अपरा गतिश्च भवतीति श्लोकसारः आचार्यैः सूचितः श्लोकं पुनः पठामः तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।